एकादश स्कन्धः अथ विंशोऽध्यायः 20th chapter श्लोका 1 उद्धव उवाच वेदिश्च प्रतिषेधश्च निगमो हीश्वरस्य ते अवेक्षते अरविन्दाक्ष गुणं दोषं च कर्मणा वर्णाश्रमविकल्पं च प्रतिलोमानुलोमजम् द्रव्यदेशवयकालान् स्वर्गं नरकमेव च वर्णाश्रमविकल्पं च प्रतिलोमानुलोमजम् द्रव्यदेशवयकालान् स्वर्गं नरकमेव च गुणदोषविदा दृष्टिम् अन्तरेण वचस्तव निःश्रेयसं कथं नृणां निषेध विधिलक्षणम् निःश्रेयसं कथं नृणां निषेध विधिलक्षणम् निःश्रेयसं कथं नृणां निषेध विधिलक्षणम् गुणदोषविदा दृष्टिम् अन्तरेण वचस्तव निःश्रेयसं कथं नृणां निषेध विधिलक्षणम् पितृदेव मनुष्याणां वेदश्चक्षुः तव ईश्वर श्रेयस्तु अनुपलब्धेऽर्थे साध्य साधनयोरपि श्रेयस्तु अनुपलब्धेऽर्थे साध्य साधनयोरपि श्रेयस्तु अनुपलब्धेऽर्थे साध्य साधनयोरपि पितृदेव मनुष्याणां वेदश्चक्षुः श्रेयस्तु अनुपलब्धेऽर्थे साध्य साधनयोरपि गुणदोषविदा दृष्टिः निगमातेन हि स्वतः निगमेनापवादश्च भिदाया इति ह भ्रमः श्रीभगवानुवाच श्रीभगवानुवाच
योगात्रयो मया प्रोक्ता नृणां श्रेयो विधित्सया योगाश्रयो मया प्रोक्ता नृणां श्रेयो विधित्सया योगाश्रयो मया प्रोक्ता नृणां श्रेयो विधित्सया ज्ञानं कर्म च भक्तिश्च न उपायोऽन्योऽस्ति कुत्रचित् ज्ञानं कर्म च भक्तिश्च उपायोऽन्योऽस्ति कुत्रचित् ज्ञानं कर्म च भक्तिश्च उपायोऽन्योऽस्ति कुत्रचित् श्रीभगवानुवाच योगाश्रयो मया प्रोक्ता नृणां श्रेयो विधित्सया ज्ञानं कर्म च भक्तिश्च उपायोऽन्योऽस्ति कुत्रचित् निर्विन्नानां ज्ञानयोगः न्यासिनामिह कर्मसु तेष्वनिर्विन्नचित्तानां कर्मयोगस्तु कामिनाम् यदृच्छया मत्कथादौ जातः श्रद्धस्तु यः पुमान् न निर्विन्नो नातिसक्तः भक्तियोगोऽस्य सिद्धिदः तावत् कर्माणि कुर्वीत न निर्विद्येत यावत् कर्माणि कुर्वीत निर्विद्येत यावत् तावत् कर्माणि कुर्वीत निर्विद्येत यावत् मत्कथा श्रवणादौ वा श्रद्धा यावन्न जायते तावत् कर्माणि कुर्वन्त न निर्विद्येत यावत् मत्कथा श्रवणादौ वा श्रद्धायान्न जायते स्वधर्मस्थो यजन्यज्ञैः अनाशी काम उद्धव न याति स्वर्गनरको यद्यन्यन्न समाचरेत् स्वर्गनरको यद्यन्यन्न समाचरेत् न याति स्वर्गनरको यद्यन्यन्न समाचरेत् स्वधर्मस्थो यजन्यज्ञैः अनासि कामोद्धव न याति स्वर्गनरको यद्यन्यन्न समाचरेत् अस्मिन् लोके वर्तमानः स्वधर्मस्थो अनघः शुचिः अस्मिन्लोके वर्तमानः स्वधर्मस्थो नखः शुचिः
अस्मिन् लोके वर्तमानः स्वधर्मस्थो ज्ञानं विशुद्धमाप्नोति मद्भक्तिं वा यदृच्छया ज्ञानं विशुद्धमाप्नोति मद्भक्तिं वा यदृच्छया ज्ञानं विशुद्धमाप्नोति मद्भक्तिं वा यदृच्छया अस्मिन् लोके वर्तमानः स्वधर्मस्थो नश्यते ज्ञानं विशुद्धमाप्नोति मद्भक्तिं वा यदृच्छया स्वर्गिनोऽपि तमिच्छन्ति लोकं निरयिनस्तथा साधकं ज्ञानभक्तिभ्यामुभयं तदसाधकम् साधकं ज्ञानभक्तिभ्यामुभयं तदसाधकम् साधकं ज्ञानभक्तिभ्यामुभयं तदसाधकम् स्वर्गिणोऽपि तदिच्छन्ति लोकं निरयिनस्तथा साधकं ज्ञानभक्तिभ्यामुभयं तदसाधकम् न नरस्वर्गितं काङ्क्षेत् नारकिं वा विचक्षणः नरस्वर्गतिं काङ्क्षेत् नारकिं वा विचक्षणः नरस्वर्गतिं काङ्क्षेत् नारकिं वा विचक्षणः न इमं लोकं च काङ्क्षेत् देहावेशात् प्रमाद्यति न इमं लोकं च काङ्क्षेत् देहावेशात् प्रमाद्यति न इमं लोकं च काङ्क्षेत् देहावेशात् प्रमाद्यति न नरस्वर्गतिं काङ्क्षेत् नारकीं वा विचक्षणः न इमं लोकं च काङ्क्षेत् देहावेशात् प्रमाद्यते एतद्विद्वान् पुरा मृत्योः भवाय घटे तसः एतद्विद्वान् पुरा मृत्योः भवाय घटे तसः एतद्विद्वान् पुरा मृत्योः भवाय घटे तसः अप्रमत्त इदं ज्ञात्वा मर्त्यपि अर्थसिद्धिदम् मर्त्यम् अपि अर्थसिद्धिदम् अप्रमत्तमिदं ज्ञात्वा मर्त्यमपि अर्थसिद्धिदम् अप्रमत्तमिदं ज्ञात्वा मर्त्यमपि अर्थसिद्धिदम् एतद्विद्वान् पुरा मृत्योः भवाय घटे तसः अप्रमत्तमिदं ज्ञात्वा सत्यम् अपि अर्थसिद्धिदम् छिद्यमानं यमैरेतैः कृतनीडं वनस्पतिम् यमानं यमैरेतैः कृतनीडं वनस्पतिम् छिद्यमानं यमैरेतैः कृतनीडं वनस्पतिम् खगस्वकेतमुत्सृज्य क्षेमं याति अलम्पटः खगस्वकेतमुत्सृज्य क्षेमं याति अलम्पटः खगस्वकेतमुत्सृज्य क्षेमं याति अलम्पटः छिद्यमानं यमैरेतैः कृतनीडं वनस्पतिम् खगस्वकेतमुत्सृज्य क्षेमं याति अलम्पटः अहोरात्रेः चिद्यमानं बुद्ध्वा युर्भयवे पतुः अहोरात्रेः चिद्यमानं बुद्ध्वा युर्भयवे पतुः अहोरात्रेः चिद्यमानं बुद्ध्वा युर्भयवे पतुः मुक्तसङ्गः परं बुद्ध्वा निरीह उपशाम्यति मुक्तसङ्गः परं बुद्ध्वा निरीह उपशाम्यते
मुक्तसङ्गः परं बुद्ध्वा निरीह उपशाम्यते अहोरात्रायमानं बुद्ध्वाय मुक्तसङ्गः परं बुद्ध्वा निरीह उपशाम्यते देहमाद्यं सुलभं सुदुर्लभम् देहमाद्यं सुलभं सुदुर्लभम् देहमाद्यं सुलभं सुदुर्लभम् प्लवं सुकल्पं गुरुकर्णधारम् प्लवं सुकल्पं गुरुकर्णधारम् प्लवं सुकल्पं गुरुकर्णधारम् मयानुकूलेन नभस्पतेरितम् मयानुकूलेन नभस्वतेरितम् मयानुकूलेन नभस्वतेरितम् पुमान् भवाब्धिं न तरेत् स आत्मः पुमान् देहमाद्यं सुलभं सुदुर्लभम् प्लवं सुकल्पं गुरुकर्णधारम् मयानुकूलेन नभस्वतेरितम् पुमान् भवाब्धिं न तरेत् स आत्मः यदा आरम्भेषु निर्विन्नः विरक्तः संयतीन्द्रियः अभ्यासेन आत्मनो योगी धारयेत् अचलं मनः अभ्यासेन आत्मनो योगी धारयेत् अचलं मनः अभ्यासेन आत्मनो योगी धारयेत् अचलं मनः यदा निर्विन्नः विरक्तः संयतेन्द्रियः अभ्यासेन आत्मनो योगी धारयेत् अचलं मनः धार्यमानं मनो यर्हि भ्राम्यदाश्वनवस्थितम् धार्यमानं मनो यर्हि भ्राम्यदाश्वनवस्थितम् धार्यमानं मनो यर्हि भ्राम्यदाश्वनवस्थितम् अतन्द्रितो अनुरोधेन मार्गेण आत्मवशं नयेत् मनोगतिं न विसृजे जितः प्राणो जितेन्द्रियः सत्त्वसम्पन्नया बुद्ध्या मन आत्मवशं नयेत् सत्त्वसम्पन्नया बुद्ध्या मन आत्मवशं नयेत्